अथ श्रीमज्जयतीर्थसुप्रभातम् वृन्दारण्यविहारि संस्कृतिविपत्संहारि सच्चेतसाम् चेतो वंशीधारिशुभौघुकारि मधुरव्याहारि हीरप्रभा प्रणयेन तन्मम मनस्सञ्चारि भूयान्महः श्रीकान्तदिव्यकरुणामृतसारलब्धा नाकाधिपत्यविभवादिति देव्यपत्या पाकादिदैत्यकुलमर्दन पुण्यकृत्या टीकाकृ जय राम सुप्रभातम् पीयूषपाकर सपूर सुधा प्रसूते सुधा मयूखा दुर्गा प्रसाद कृ जयराटव सुप्रभात विद्यावदग्रसरमण्डलमान्यविद्यारण्याभितद्विपविदारण पञ्चवक्त्रा विद्या निरवद्य गुणैश्च हृद्या टीकाकृदार्य जयराटव सुप्रभातम् कारुण्यभासुरवयस्य पि सम्पदाढ्ये लावण्यशालिललनायुगलेऽप्युदूढे वैराग्यवैभव विजृम्भितदण्डिवर्या टीकाकृदार्य जयराट् सुप्रभातम् साक्षात्कृताच्युत सुधाश नराक्षु भिक्षा न तृप्तय रगोळ गुहा निवासा टीका कृदार्य जय राट् अक्षोभ्य चित्त अक्षोभ्य चित्तविषयैः अक्षोभ्य तीर्थ गुरु तीर्थ परीक्षितौ जहा आयत्ततामुपगताक्ष महोक्ष पूर्वम् टीकाकृदार्य जयराट् तव सुप्रभातम् भक्ताबलेरभयदाय कदण्डधारिन् सन्न्यासि वर्य भजतां विपुलार्थदायिन् संसारतापहर दिव्यतपःप्रभावा टीकाकृदार्य जय सुप्रभातम् श्रीराघवेन्द्र गुरवो गुरु सार्वभौमा आमोदिनीं परिमलेन सुधाम् विधाय आमोदयन् विबुध वृन्द मन्दमेव टीकाकृदार्य जय राट् सुप्रभातम् सतता अशेषार्थिमोदसतता दोषाकरस्य चरिता काषाय वस्त्रगुणकोषायितान्तरपरेषां निदर्शन कृते परेश

पार्थाप्तसारथिहरे विजये समर्थ तीर्थाङ्घ्रि पद्म भगवन्महिमानुभूते टीकाकृदार्य जय राट् तव सुप्रभातम् छाया समं प्रादर्शयो परसुखं स्वनिदर्शनेन मायाभिमायि भटमर्दनवाद युद्धे टीकाकृदार्य जयराटव सुप्रभातम् गूढार्थभावगुरुमध्वमुनि प्रबन्ध स्पष्टाशय प्रकटनापटु टीकयायः व्याख्यन् प्रमोद भरितान् विबुधान् त्वधास्त्वं टीकाकृदार्य जयराटव सुप्रभातम् जीमूतवाह सुखतीर्थमुनिप्रणीत ग्रन्थालिभारवहनातुलभाग्यशालिन् भास्वन्महोक्षव पुषासफलीकृतायुष्टिकाय जय राटव सुप्रभातम् महानुभावैः सम्पत्प्रदेति च निजानुभवेन गीताम् क्षोणी सुधायित सुधां सुधिनां मुदेदाः टीकाकृ जय रातव सुप्रभातम् काषाय भूषण निरस्तमनकषाया कोषायितामलगुणातुल रत्नराशेः दूर महामनीषा टीकाकृदार्य जयराटव सुप्रभातम् निर्माय निर्मलमनासमयप्रबन्धान् निर्माय नर्मव च साकविचक्रवर्तिन् निर्मायि वादतिमिरं जगदा दशोऽस्त्वम् टीकाकृदार्य जयराट तव सुप्रभातम् स्वर्मा निप्रणय केलिजुगुप्सयायः शर्मा वहं च रममाश्रममाश्रयं कर्माणि विस्मय करोर्धराया। लीकाकृदार्य जयराट् सुप्रभातम् भर्म भ्रम प्रसविदिव्यतनुप्रभावन् कूर्माङ्गवद्विष यथा विचलेन्द्रियाणां दुर्मार्गतो धृतनिवर्तनशक्तिशालिन् टीकाकृदार्य जय राटव सुप्रभातम् <coughs> दृढीयो वर्मा दधंश्च यः घर्मां टीकाकृदार्य जयराटव सुप्रभातम् सात्रा जितिरमणसूत्रकृदाशयज्ञ सुत्रा मपुत्रसुरयन्त्र न सूत्रधारिन् सुत्रातभक्तशतसत्र सुत्रा सुत्रा पवित्रितात्मन् टीकाकृदार्य जयराट तव सुप्रभातम् दुर्गादयामृतलताफलरूपघण्टा नादान्निरस्तदुरिताशयया तु धाना पूगीफलेन सफलीकृतपुण्यशाखिन् टीकाकृदार्य जय राट् निलिन्दाय मान हृदया मन्दान्यसौख्यकर मन्दारपादपशताम् शताम्दाय केप्सितमुदा वृन्दारकप्रवरवृन्दार्चमानपदभिन्दान भक्तविपदा ृन्दार सुविवृतसुखतीर्था गाधभावार्थतीर्थ प्रमति तदुरपार्थ सत्कृते पार्थ सुकृत कृतार्थ प्रार्थितार्थ प्रदातः यदि वरजयतीर्था ये, ये, ये सुप्रभातम् यतात्ममहताम् परायत मनीषवर्यस्तुत प्रभाय त न भूसुधायित सुधा सुधा शुभाय तप आचरन् भव जयातनापीतिहन् यतीश जयतीर्थयते प्रभातं त्रेतायुगे रघुपते विशिख प्रहार निर्धोतपापनिचयस्व कृताधिगत्यै पार्थो भवो हरिवृकोदरसेवनार्थी टीकाकृदार्य जयराट् तव सुप्रभातम् स्वर्गे भुवि हनितरां विषयोपभोगालं बुद्धिता सहजतीव्रजुगुप्सपूर्वम् तुर्याश्रमं विधृतवानसि विश्रमार्थं टीकाकृदार्य जयराट् तव सुप्रभातम्

काद्यया शुभतते टीकाग्रदार्यभयशोकापदो भवनराजरपते नराकार निर्जरपते ब्धजन्मा क्षामान्यया करुणया महतां गुरूणा क्षेमा वहं व्यरचयज्जडधि कपीदम् एकाग्रदार्य जय राटव सुप्रभातम् सुधा प्रवचनाचार्य गुरुणां गुरुशेखराः सद्ये ध्यानमुनीशाः प्रसीदं तु प्रभात नित्यम् प्रभात समये गुरु सुप्रभात स्तोत्रम् पठन्ति दृढभक्तिभरान्विताये तेषाम् भवन्ति सकलान्यपि सुप्रभातान्याविर्भवन्ति च भवन्ति सुमङ्गलानि इति गलगलीरामाचार्यकृत श्रीमज्जयतीर्थसुप्रभातम्